अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दूर्वासऋषिः अनुष्ठुप्छन्दः त्रयम्बकरुद्रो देवता ह्रां बीजं श्रीं शक्तिः ह्रीं कीलकं मम मनसोभीष्टसिद्ध्यर्थे जपे विनियोगः ह्रामित्यादिषड्बीजैः षडङ्गन्यासः ध्यानम् शान्तं पद्मासनस्थम् शशिधरमकुटम् पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदम् दक्षभागे वहन्तम् नागं पाशम् च घण्टां प्रलयहुतवहं साङ्कुशं वामभागे नानालङ्कारयुक् स्फटिकमणिनिभं पार्वतीसं नमामि दूर्वासौवाच प्रणम्यसिरसा देवं स्वयम्भुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्म प्रवक्ष्यामि अङ्गं प्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्धं निर्मितं पुरा रुद्रो मे जाग्रतः पातुः पातु पार्श्व्यहरस्तथा शिरो मे ईश्वरः पातु, पातु। ललाटं नीललोहितः नेत्रयोस्त्रैम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शिम्भुः नासिकायां शिवः वागीशः पातु मे जिह्वाम् ओष्ठौ पात्वम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवाम् बाहूंश्चैवपि नाकधृत् हृदयं मे महादेवः ईश्वरो व्यात्स्थनान्तरं नाभिं कटिं च वक्ष्यश्च पातु सर्वम् उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूपः शिवः स्वरं रक्षतु सर्वेशो गात्राणि च क्रमं वज्रशक्तिधरं चैव पासां कुशधरं तथा गण्डशूलधरं नित्यं रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु मां शीतोष्णादथकालेषु तु हि न द्रुमकण्टके निर्मनुष्ये समे मार्गे पाहि मां वृषभध्वज इत्येतद्रुद्रकवचम् पवित्रं पापनाशनं महादेवप्रसादेन दूर्वासमुनिकल्पितं ममाख्यातं समासेन न भयं तेन विद्यते प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं विद्यार्थी लभते विद्याम् धनाधि लभते धनं कन्यार्धि लभते कन्यां न भयं विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षार्धि मोक्षमाप्नुयात् त्राहि त्राहि महादेव त्राहि त्रयीमया त्राहि मां पार्वतीनाथ त्राहि मां पाशं खट्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवेश त्राहि मां जगदीश्वर शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमनागमने चैव त्राहि मां भक्तवत्सल त्वं चित्वमादितश्चैव त्वं बुद्धिस्त्वं परायणं कर्मणा मनसा चैव त्वं बुद्धिश्च यथा सदा सर्वज्वरभयं छिन्दी सर्वशत्रून्निवक्त्याय सर्वव्याधिनिवारणम् रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्यो नमः इति स्कन्दपुराणे दूर्वासप्रोक्तं श्रीरुद्रकवचं सम्पूर्णम्